श्रीस्तुतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षपीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमा प्रार्थनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावद्वरे वापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वम् स्तोतव्यत्वं दिशति भवती देहिभिः स्तूयमाना तामेव त्वामनितरगतिः स्तोतुमाशंसुमानः। सिद्धारम्भः सकलभुवन श्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात् यत्सङ्कल्पाद्भवति कमले यत्र देहिन्यमीषां जन्मस्थेमा प्रलयरचना जङ्गमा जङ्गमानां त्वत्कल्याणां किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवती पादलाक्षारसाङ्कं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चैत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषच्चित्तं विमलमनसां मौळयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः उद्देश्यत्वं जननि भजितो रुज्जितोपादिगन्धं प्रत्यग्रूपे हविषयवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमै नित्यमन्विष्यमाणो नावच्छेदं भजति महिमानर्तयन्मासनं नः पश्यन्तीशो श्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्या त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमाद्यूतवृत्तौ ब्रह्मेशाद्या दधति युवयो रक्षसारा प्रचारम् अस्येषा नात्वमसि जगतः संशयन्ती मुकुन्दं लक्ष्मीपद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिणाम्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कचितपदरे त्वत्प्रियं लोकनाथं किन्तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दैवतं दम्पतीनः आपन्नार्ति प्रशमनविधौ बद्धदीक्षस्य विष्णोः आचुक्यस्त्वां प्रियसहचरीम् ऐकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोक्षिप्तैरिव मधुरता दुग्धराशेस्तराङ्गैः धत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविमलै नित्यमानन्दसिन्धौ
इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाग्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैकलक्ष्यो महेन्द्रः पद्मे तासां परिणितरसो भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्बोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारास्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चिन् गजेन्द्राः आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां शापाक्रान्ताः शरणमगमन् सावरोधासुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारास्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्राणाव्रतिभिरमृतसारा नीलाम्बुवाहैः अम्भोजानामुषसि मिषतामन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यामहमिकां तन्वते सम्पदोघाः योगारम्भः त्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथमिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यन्तधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरा स्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदितः स्रग्नः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं चेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजनना ग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननी युवयोरेकसेवाधिकारे मायालीढं विभुवमखिलं मन्यमानास्तृणाया प्रीत्ये विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गः प्रशमनफलं वैदिकं धर्मसेतुं सेवे देवी त्रिदशमहिळा मौळिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासा प्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चिन्याग्लपितमनघै आर्धियेताः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरो भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यता शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवन् वासुदेवः पिता मे जातः सोऽहं जननी युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किलास्मेर्वक्त्रा विभासि कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिनिः सन्निधत्तां सदा मे सैषा देवी सकलभुवनः प्रार्थना कामधेनुः
कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनाः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्प्यमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् खलु कलिशनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयायाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।